श्रीसुप्तम् ओ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीं लक्ष्मीं जातवेदो वेदो म आवह ता म आवह जात वेदो अश्वपूर्वां रथमध्याम् हस्तिनाद प्रबोधिनीम् श्रियं देवी उपौ हये श्रीर्मा देवी घृषताम् कासोस्मिताम् हिरण्य प्राकाराम् आद्राम् ज्वलन्तीं तर्पयन्तीम् पद्मे स्मितां पद्मवर्णां तामि गोपौ हये श्रियम् चन्द्राम् प्रभासां यशसा ज्वलन्तीम् श्रियं लोके देवजुष्टा ीम् शरणमहम् प्रपद्ये लक्ष्मीर्मे नश्यताम् आमृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु माम् देव सखः कीर्तिश्च मणिना सह प्रादुर्भुतो सुर श्रीं कीर्ति वृद्धिं ददातु मे शुष्पपासामलाम् ज्येष्ठाम् अलक्ष्मीम् नाशयाम्यहम् अभूतिम् समृद्धिं च सर्वान् निर्णुद मे गृहा गन्धद्वाराम् दुराधर्षां नित्यपुष्टाम् करिषिणीम् ईश्वरीम् सर्वभूतानां तामि गोपह्वये श्रियम् मनसः काममाकुतिम् वाचः सत्यमशीमहि पशूनाम् रूपम् भूता मयि सम्भव गर्दमा श्रियं वासय मेकुले मातरं पद्ममालिनी आपसृजन्तु सिद्धानि चित्रितवस मे गृहे निज देवीं मातरं श्रियं वासय मेकुले आद्रां पुष्करिणीं पुष्टिपिङ्गलां <San> yashkin, lakshmi, -e -e yakshmi, -so ीं यष्टिं सुवर्णां हेम मालिनीम् सूर्याम् हिरणमयीं लक्ष्मी जातवेदो म आवह काम आवह जातवेदो लक्ष्मी मनपगामिनी यस्याम् हिरण्यम् प्रभुतम् गावो दासोश्वान् विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जिहुयादा दशर् च श्रीकामः सततम् जपे पद्मानने पद्म उरु पद्माक्षी पद्म सम्भवे तन्मे भजसि पद्माक्षी येन सख्यम् लभाम्यहम् अश्वदायै बोधायै धन पद्मदनाय काक्षी विश्वप्रिये विष्णु मनोनुकूले पत्पादपद्मम् मयि सन्निधस्वम् पुत्र पौत्रम् धनम् धान्यम् हस्ताश्वादिगवेरथम् प्रजानां भवसि माता आयुष्मन्तम् करोतु मे धनमग्निर्धनम् वायुर्धनम् सूर्योधनम् वसु धनमिन्द्रो धनम बृहस्पतिर्वरुणम् धनम् देय सोमम् पिब सोमम् पिब तू वृतः सोमम् धनस्य सोमिनो मह्यम् ददातु सोमिनः न क्रोधो न च मात्सर्य न लोभो नाशुभामतिः भवन्ती कृतपुण्यानाम् ष्णुपत्नीं क्षमां देवी माधवी माधव प्रिया लक्ष्मीं प्रियसखीं देवीं नमाम्यचितवल्लभा महालक्ष्मीं च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मि प्रचोदया श्रीवर्चस्वमायुष्यमारोग्यमाविधाचो भवानम् महीयते धान्यम् धनम् पशुम् बहुपुत्र शतसंवत्सरं दीर्घमायुः